सामान्यः मङ्गलाचरणं कुर्मः। विश्वदेव सवितर्दुरितानि पराशुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। गन्तव्यः अन्तु अन्यत्रैव गतः। हा, अमरकोशस्य मङ्गलाचरणम्। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। अस्तु, मुनित्रयस्यापि स्मरणं जातम्। अमरकोशस्य तु मङ्गलाचरणं वयमत्र कुर्मः एव। भवतु, गते पाठे अस्माभिः किं किं पठितं तत् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। वयम् अस्माकं क्रमे षट्चत्वारिंशः पाठः गतपाठः प्रवृत्तः। तत्र इन्द्रस्य यद् वज्रम् अस्ति तस्य नामानि वयं दशनामानि पठितवन्तः। ह्रादिनी वज्रमस्त्री स्यात् कुलिशं भिदुरं पविः शतकोटिस्वरुशम्भो दम्भोलिरशनिर्द्वयोः। एतं श्लोकं वयं गते पाठे पठितवन्तः। षट्चत्वारिंशः पाठः आसीत्, सप्तचत्वारिंशश्च श्लोकः एषः जातः आसीत्। इदानीं तावत् तत्र अस्माकं क्रमे स्वर्गवर्गस्य सप्तचत्वारिंशः पाठः आरब्धः भवति। तत्र देवानां रथस्य आदौ नामानि, ततः देवर्षेः एकं नाम, देवानां रथस्य नामद्वयं, देवर्षेः एकं नाम, अपि च देवसभायाः नामद्वयं, त्रीणि नामानि च अमृतस्य पठिष्यामः। पद्यं भवति एवं। क्षणमेकं केऽपि प्रविशन्ति। अस्तु। व्योमयानं विमानोऽस्त्री नारदाद्याः सुरर्षयः स्यात् सुधर्मा देवसभा पीयूषममृतं सुधा। एतेन श्लोकेन अग्रिमं तत्र इमानि नामानि पठनीयानि सन्ति। तत्र द्वे देवरथस्य आदौ एतत् पश्यामः। आम्, किमुक्तं? व्योमयानं विमानो स्त्री इति अस्ति। क्षणमेकम्। तत्र व्योमयानम् इत्यस्य विग्रहं प्रदर्शयति, मूले कथयति, व्याख्याता कथयति, व्योम्नि यान्ति अनेन। व्योमन् शब्दः नकारान्तः, नपुंसकलिङ्गः। व्योम व्योम्नि व्योमानि नामन् इति शब्दवत् अस्य रूपाणि भवन्ति। तर्हि तत्र व्योम्नि अर्थात् आकाशे यान्ति, गमनं कुर्वन्ति, अनेन तादृशं तादृशः विमानविशेषः तत्र व्योमयानम् इति उच्यते। तत्र व्योमन् शब्दः तु ज्ञे वृत्तौ इति धातोः नामन् सीमन् इत्यादि उणादिसूत्रद्वारा निपात्यते। मनिन् प्रत्ययान्तः निपात्यते।
अथवा वि उपसर्गपूर्वात् अवतेः व्याप्त्यर्थत्वात् औणादिके सर्वधातुभ्यः मनिन् नाम मनिन् प्रत्ययान्तः अपि निपात्यते इति शब्दकल्पद्रुमकारः कथयति। आका आकाशम् इति अस्य अर्थः। नपुंसकलिङ्गे एषः शब्दः भवति। ततः व्योम्नि यान्ति अनेन इति तृतीया श्रूयते खलु, तृतीया करणे भवति। अतः एव कथयति अग्रे करणे ल्युट् नाम व्योमन् इति उपपदे या प्रापणेति धातोः करणे ल्युट् प्रत्ययः क्रियते। ल्युटः यु अवशिष्यते तस्य स्थाने। तत्र एषा ल्युट् प्रायः करणाधिकरणयोश्च 3317 इति कथयति। तदेव खलु श्यामः एकवारं। ल्युट् ल्युट् ल्युट्। तदेव अस्ति करणाधिकरणयोश्च इति सत्यं। कर्णे अधिकरणे च कारकधातुर्ल्युट् प्रत्ययः भवति इद्मः प्रप्रश्चनः। अस्तु, तर्हि प्रकृते ल्युट् ल्युटः यः यु तस्य स्थाने अनादेशः भवति व्योम। आ, आम्, ततश्च व्योमन् या यु, यु स्थाने अनादेशः व्योमन् या आन सवर्णदीर्घः यान न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः। व्योमयान विभक्तिकार्यं कुर्मश्चेत् व्योमयानम् इति सिद्धं भवति। एकं नाम द्वितीयं नाम अस्ति विमानः। विशिष्टं मानयन्ति अनेन इति विग्रहे तत्र वि इति उपपदे मानधातोः तत्र पुंसि संज्ञायां घः प्रायेण इत्यनेन सूत्रेण घ प्रत्ययः भवति। घ प्रत्ययस्य अ अवशिष्यते। तर्हि वि मान मानयन्ति एवं रीत्या अत्र एषः मानधातुः चौरादिकः स्वीकृतः। चुरादिगणे मानधातुः अस्ति खलु, पश्यामः एकवारम्। धातुपाठः मानबदलांशान् दीर्घश्चाभयासस् इति सूत्रमपि अस्ति खलु एक भौवादिकः अस्ति खलु, पश्यन्तु। मानस्तम्भे मानपूजायाम्। हम्म? तर्हि स्वार्थण्यन्तात् घ प्रत्ययः अत्र वक्तुं शक्यते। आ, स्वार्थण्यन्तः यः नास्ति सः अपि पूजार्थकः एव अस्ति। परन्तु प्रेरणार्थकस्य णिचः अत्र तथा हेतुः न दृश्यते। अतः स्वार्थण्यन्तः यदि अस्ति किमुक्तं विशिष्टं मानयन्ति अनेन। हम्म? विशिष्टः यः यत्किमपि विशिष्टम् अस्ति तत् मानयन्ति सम्मानयन्ति। अथवा मानधातोः अन्येपि अर्थाः भवितुमर्हन्ति। धातूनाम् अनेकार्थत्वं स्वीकृत्य युक्तियुक्तः अर्थः स्वीकर्तुं शक्यः। तर्हि यदि सम्माननार्थः एव अत्र ग्राह्यः तर्हि नाम इदानीं कश्चन अतिथिः आनेयः अथवा नेयः, तदर्थं साक्षात् विमानव्यवस्था अस्ति। अतः तादृशाः विशिष्टाः ये सन्ति ते मान्यन्ते। हम्म? अथवा तान् विशिष्टान् अथवा तं विशिष्टं मानयन्ति येन तद् विमानं भवति। अतः अत्र करणार्थे घ प्रत्ययः। विशिष्टं मानणिच् घ अणेरणिटि इति घ अणेः लोपः भवति। विश् वि मान
विमान विभक्तिकार्ये कृते एतद् लिङ्गद्वये अपि भवति। अस्त्री इत्युक्तं खलु। तर्हि यस्य लिङ्गस्य निषेधः कृतः ततः अवशिष्टं यल्लिङ्गद्वयं तद् विमानशब्दस्य भवति। अतः विमानं विमानः उभयथा अपि भवति। हम्म। एवं रीत्या। विमानः कुत्र प्रयोक्तव्यं महोदय? सर्वत्र तु विमानम् इति एव दृश्यते। न चिन्ता नास्ति। तत्र प्रसिद्धिः जाता नपुंसकलिङ्गस्य, परन्तु पुल्लिङ्गे अपि प्रयोक्तुं शक्यते। अतः तत्र क्लेशः नास्ति, परन्तु कदाचित् एवं लोके अतीव प्रसिद्धः कश्चन व्यवहारः रूढः भवति। तदा वयं तद्विपरीतं वदामः तर्हि तत् किञ्चित् लोके लोकः अन्यथा इव चिन्तयति, यद्यपि तत् शुद्धं भवति। अत एव एका उक्तिः अस्ति, यद्यपि शुद्धं लोकविरुद्धं न करणीयं नाचरणीयम्। यद्यपि शुद्धम् अस्ति, परन्तु लोकविरुद्धमस्ति। उदाहरणाय सूत्रशब्दः अर्धर्चादिगणे पठितत्वात् उभयलिङ्गी अस्ति। पुल्लिङ्गे अपि अस्ति नपुंसकलिङ्गे अपि अस्ति। तथापि अष्टाध्याय्यां सूत्राः सन्ति। प्रायशः लोके एतादृशपुल्लिङ्गप्रयोगः कदापि न श्रूयते, परन्तु सूत्रशब्दः अस्ति, उभयथापि अस्ति। अतः क्वचित् यदि वदामः सूत्राः सन्ति तर्हि अनुक्षणम् अवधानं भवेत्, अथवा नाम सः प्रसिद्धः व्यवहारः लोके नास्ति। अतः एवमपि अस्ति विशेषः। अतः विमानं यद्यपि नपुंसकलिङ्गे पर्याप्ततया श्रूयते, तथापि क्वचित् तु वाङ्मये पुल्लिङ्गता अपि दृश्यते। अतः एव कोशकारेण तत्र लिङ्गनिर्देशः उभयथा कृतः। अस्तु। अस्तु। इदानीं देवर्षेः एकं नाम। एतत् सर्वं देवलोकसम्बद्धम् अस्ति। अपि च किमपि किमपि यत्किमपि वयं स्वर्गवर्गे पठन्तः स्मः तस्य सम्बन्धः प्रत्यक्षं वा परोक्षं वा स्वर्गेण साकम् अस्ति। अतः एषः स्वर्गवर्गः। देवाः, इन्द्रः, विष्णुः, शिवः, इन्द्रपत्न्यः, किमपि पत्नी। अस्तु। तर्हि नारदवर्यस्यापि देवलोकेन सह विशेषः सम्बन्धः, यतः सः स्वयमपि वस्तुतः देवः, सुरर्षिः। अतः एव उक्तं नारदाद्याः सुरर्षयः इति। नाम नारदादयः आदिशब्देन तत्र अन्येपि ग्राह्याः, अन्ये ये ऋषयः सन्ति तेषु प्रमुखः तत्र देवलोके भवति यः, सः नारदः इति। तत्र नृ धातोः अच् प्रत्यये कृते नृ धातुः, तस्मात् अच् प्रत्यये कृते नरशब्दः सिद्धः भवति। तत्र कथयति नारशब्दम् आदौ ज्ञापयति। यदि नारदशब्दः अवगन्तव्यः, नरस्य धर्म्यम्, नाम नरस्य धर्म्यं नाम यत् धर्मात् अनपेतं भवति तद्धर्म्यम् इत्युच्यते। नाम धर्मात् अनपेतं नाम अपेतं न भवति, धर्मात् विमुखं न यद्भवति तद्धर्म्यं भवति। नाम नरस्य यत्किमपि धर्मयोग्यं कार्यं कर्तुम् अथवा धर्मयोग्यं यत्किमपि भवति तद् नारं भवति। अतः नरशब्दात् नरात् चेति वक्तव्यम् इति वार्तिकेन अणप्रत्ययः भवति। तद्धितः एषः अण्। नर अ आदिवृद्धिः, नकारोत्तरवर्तिनः अकारस्य वृद्धिः। नार अ नार इति शब्दः सिद्धः भवति। यदि नार इति शब्दस्य कोऽर्थः, नाम नरेण, नरशब्दः मानववाचकः अपि अस्ति, पुरुषवाचकोऽपि अस्ति।
नरेण यत्किमपि धर्ममार्गे चलित्वा क्रियते, धर्म्यं यत्किमपि क्रियते तन्नारं भवति। नारं ददाति इति विग्रहे नार इति उपपदे आतोनुपसर्गे कः इति सूत्रेण कप् प्रत्ययो भवति। नार दा क आतोलोपे इति च इत्यनेन दा इत्यत्र विद्यमानस्य आकारस्य लोपः भवति। नारद अनारद विभक्तिकार्ये कृते नारदः इति रूपं सिद्धं भवति। अन्यदपि व्युत्पत्तिप्रकारः उक्तः अस्ति। नारम् अर्थात् पानीयम् इत्युक्तं पूर्वं कदाचित् उक्तम् एतेन व्याख्यायाम् अथवा कुत्रचित्। नारम् अर्थात् पानीयं तत् पितृभ्यः सदा भवान् ददाति। अत्र पूर्णविरामः नास्ति, दोषवशात् अस्ति। पितृभ्यः सदा भवान् ददाति तेन ते नाम नारदेति भविष्यति इति आगमः। आगमशास्त्रे क्वचित् एवं तस्य अस्ति। तर्पण इत्यादिषु श्राद्धकर्म भवति खलु, तर्पणं क्रियते तत्र पितृभ्यः स्वधा पितृभ्यः स्वधा पितृभ्यः स्वधा एवं रीत्या त्रिः उक्त्वा जलं दीयते खलु। अतः तथा रीत्या प्रकृते अ, भवान् तथा न पितृभ्यः ददाति, अतः एवं रीत्या अपि भवतः नाम नारद इति भवति इति आगम्यशास्त्रे क्वचित् लिखितम् अस्ति। एवम् अन्याः अपि व्युत्पत्तयः उक्ताः वर्तन्ते। अत्र द्वित्राः एव विचार्यन्ते। अग्रे गच्छामः। द्वे देवसभायाः स्यात् सुधर्मा देवसभा इति अस्ति। आम्, सुधर्मा देवानां सभा देवसभा सम्यक्, परन्तु अत्र मुख्यः शब्दः यस्य विचारः करणीयः सः कः, सुधर्मा इति अस्ति। शोभनः धर्मः अस्याम् इति विग्रहः भवति। बहुरीः च समासः अत्र भवति। शोभनार्थे सु इति शब्दः स्वीक्रियते। सुधर्म इति समासात् धर्मादनिच् केवलात् अनेन सूत्रेण अनिच् इति समासान्तः प्रत्ययः भवति, तस्य अन् अवशिष्यते। सुधर्म अन् यस्येति च सुधर्मन्, नाम यस्येति च इत्यनेन मकारोत्तरवर्तिनः अकारस्य लोपः सुधर्मन् क्षन्तव्यः। ततः आम्, डाबुभाभ्यामन्यतरस्याम् इत्यनेन डाप् भवति। सुधर्मन् आ टेर्लोपः सुधर्म आ सुधर्मा सुधर्मा सुधर्मे सुधर्माः इति आकारान्तस्त्रीलिङ्गशब्दवत् रूपमत्र भवति। संस्कृतपत्रिका काचित् भवद्भिः पठिता श्रुता स्यात् सुधर्मा इति। न तद् अपि अत्यन्तं विचिन्त्य विद्वद्भिः नाम स्थापितमस्ति। एवं अपि च धर्मशब्दः तु धृधातोः मनिन् प्रत्यये कृते सिद्ध्यति। तद् यथाक्रमम् अग्रे यदा आगमिष्यति तदा द्रक्ष्यामः। इदानीं तत्र त्रीणि नामानि अमृतस्य सन्ति। पीयूषममृतं सुधा इति। सम्यक्। तत्र प्रथमं नाम वर्तते पीयूषम्। पीयते, पीय इति सौत्रः धातुः, नाम धातुपाठे साक्षात् न दृश्यते, सूत्रे कुत्रचित् पठितः वर्तते। उणादिसूत्रे एव पठितः अस्ति। पीये रूषन्, पीये रूषन् इति पीय धातोः ऊषन् प्रत्ययः, तस्य ऊष इति अवशिष्यते। पीय ऊष पीयूष। अतः तत्र पीयूषः इति सिद्ध्यति।
क्वचित् पेयूषम् इत्यपि दृश्यते। पीयूषं पेयूषं नाम तदेव कथयति बहुलवचनात् पक्षे गुणः। पीय इति सौत्रधातोः ईकारस्य गुणः विकल्पेन दृश्यते बहुलवचनात् उणादयो बहुलम् इत्युक्तत्वात्। अतः पीयूषं पेयूषं, परन्तु लोके तु व्यवहारः प्रसिद्धः पीयूष इति शब्दस्य एव अस्ति अमृतार्थे मान्यः। अतः पीयूषम् इति एका संज्ञा। अमृतम् इति अपरं नाम अस्ति। अत्र पश्यन्तु, न म्रियन्ते अनेन। तर्हि नै उपपदे मृङ् प्राणत्याग इति धातोः तनिमृङ्भ्यां किच्च इत्यनेन तन् प्रत्ययः भवति। न मृतन् सः कित् भवति, अतः धातोः गुणः न भवति। न लोपो नयः इत्यनेन नकारस्य लोपो भवति। अमृत अमृता विभक्तिकार्यं कृतं चेत् अमृतम् इति सिद्ध्यति, येन मरणं न भवति। एतादृश अमृत पदार्थेषु बहूनां कृते अमृत इति संज्ञा दत्ता अस्ति, खाद्यपदार्थेषु अपि अस्ति। अस्तु। अन्येपि अर्थाः भवितुमर्हन्ति, यथा अमृतं यज्ञशेषे स्यापीयूषे सलिले घृते अयाचिते च मोक्षे च नाधन्वन्तरि देवयोः। एवम् अमृतशब्दः अपि नानार्थकः भवति। धन्वन्तरी अपि अर्थः भवति, देवः अपि अर्थः भवति, मोक्षः अपि अर्थः भवति, अयाचितम् इत्यपि अर्थः भवति। जलं जलमपि अमृतं भवति। घृतं पश्यन्तु, आयुर्वेदे उच्यते आयुर्वै घृतम् इति। अपि च तत्र आयुर्वै छागं, छाग्याः दुग्धं घृतम् इत्यपि अमृतम् इत्युच्यते। गोः कपिलागोः क्षीरमपि अमृतम् इत्युच्यते। अतः बहवः शब्दाः सन्ति यत्र अमृतशब्दप्रयोगः कृतः दृश्यते। सुधा इति अस्ति अग्रिमं नाम, अग्रिम आख्या। सुखेन धीयते नाम सुख, धेट् पाने इति धातुः भवति। पानं नाम तदेव कण्ठदेशात् कस्यचित् तरलपदार्थस्य अधोभागं प्रति नयनं नाम उदरं प्रति नयनं पानं। तर्हि सुखेन धीयते इति अर्थे सु इति उपपदे धेट् पाने इति धातोः आतश्चोपसर्गे इत्यनेन कर्मणि अङ् इति प्रत्ययः भवति। तर्हि सुखधे अ तत्र आदेच उपदेशेष इति इत्यनेन धेट् इत्यत्र विद्यमानः यः एकारः तस्य आत्वं क्रियते। आ इति आदेशः। सुधा अ अङ् एतस्य अ अवशिष्यते। पुनः आतोलोपेटि च इत्यनेन आलोपः। सुध सुध। ततः अजाद्य तष्टाप् इत्यनेन टापि सुधा नाम अमृतं तादृशं भवति यस्य पानं सुखेन भवति, कष्टं न भवति। अतः अमृतस्य स्त्रीलिङ्गे अपि एकं नाम वर्तते सुधा इति। एवं रीत्या एषः शब्दः अत्र सिद्धः भवति। सामान्यः अद्यतनपाठं पुरस्कृत्य कश्चन प्रश्नश्चेत् उपस्थाप्यताम्। समूहे यदि प्रश्नः कश्चन कृतः तर्हि तस्य उत्तरम् अहं समूहे एव दास्यामि। अद्यतनपाठमादाय प्रश्नं पृच्छन्तु मान्यः। आं वंशीजी। आं महोदय। महोदय, तत्र प्रश्नद्वयमस्ति। एकं आम् तु
पीयूषः पेयूषः समानार्थकौ स्तः किल? आम् मान्यः। अस्तु। आ, गुणः भवति, अतः तत्र पे इति अपि भवितुम् अर्हति, पीयूषः पेयूषः। आम्, अस्तु। गुणः विकल्पेन। हा, द्वितीयमस्ति सुरर्षयः इति। तस्य विषये चिन्तनं न जातं। तत्र नारदाद्ये किमस्ति, नारदाद्याः सुरर्षयः। आमाम्। पश्यन्तु अन्ते एकं देवर्षे, नाम अत्र नाम तु हम्म, प्राधान्येन एकमेव उक्तं वर्तते, किं? नारदः। अस्तु। परन्तु तत् नारदादयः नाम एतत् किञ्चित् पादपूर्तेः आग्रहेणापि एवम् उक्तमस्ति अत्र। अ, तथापि नाम प्रकृते सुरर्षे नाम सुराणां ऋषयः देवलोके केचन सन्ति। अस्तु। तेषु आदिः नारदः अस्ति। सुरशब्दस्य पूर्वम् अस्माभिः आम् आम् दृष्टं महोदय। देवनामसु सुरशब्दः आगतः अस्ति। ऋषिशब्दः अपि तत्र अग्रे आगच्छेत्। तत्र किमुच्यते, ऋष इति धातुः एव अस्ति, तस्मात् औणादिके इन् प्रत्यये कृते ऋषिः इति शब्दः सिद्धः, ऋषि इति शब्दः सिद्धः भवति। नाम यद्यपि अत्र आदिशब्देन केषां ग्रहणं करणीयं? नारदः आदिः, येषां ते नारदादयः। आदिशब्देन केषां ग्रहणं करणीयम् इति यद्यपि साक्षात् नोक्तं, तथापि अ, प्रकृते मुख्यतया या संज्ञा अस्ति सा तु एका एव उक्ता अस्ति, का? नारद इति। अतः नारदादयः ये नारदादयः केचन तत्र देवलोके सन्ति, ये सुरर्षयः सन्ति, तेषु नारदः प्रथमः अस्ति। आदिशब्देन अन्येपि गृहीतुं शक्यन्ते, बृहस्पत्यादयः अन्येपि ये देवलोके भवन्ति। एवमत्र अभिप्रायः अवगन्तव्यः मान्यः। आम् अस्तु महोदय। तत्र अपि तत्तु अवगतं। तत्र व्याख्यानेषु न इति दत्तं, किमर्थं दीर्घं दत्तं तत्र? न कुत्र? यत् पठितं अधुना एव, तत्र किं, कस्मिन् तत्र अत्र पश्यन्तु, अत्र वदन्ति वा? अन्तिमवाक्ये पश्यन्तु, न इति दीर्घं न इति भवति किल, न इति अपि अस्ति वा? व्याख्यायाम् इति उच्यते वा? अत्र पश्यतु, कुत्रापि दर्शितं तत्र सुधायाम् इति किम, सुधायाम् इति तत् व्याख्यानेषु हा। अन्तिमं पदं यत् भवता उक्तं, आ, एकवारं पश्यतु तत्र। हम्म, अहं फलकं दर्शितवान् अस्मि, कृपया दर्शयतु। वदामि वदामि तत्र तत्र अयाचित्ते च मोक्षे च न धन्वन्तरी देवयोः। हा, अयाचिते च मोक्षे च न, न अर्थात् पुरुषः पुल्लिङ्गे भवति इति भावः। कथम् अवगन्तव्यं न इत्युक्ते पुल्लिङ्गे अस्ति इति? तत्र न नरौ नरः। ओ तत् नृशब्दः, नृशब्दः। नृशब्दः वा? अस्तु अस्तु। तत्र पितृ एतस्य पिता, तद् हम्म, नृ इत्यस्य न, आं सत्यं सत्यम् अस्तु। अहं अतः पुल्लिङ्गे अस्ति इति भावः। एवं वा? अस्तु अस्तु, धन्यवादः। पीयूषशब्दः एषु एषु अर्थेषु पुल्लिङ्गे भवति, अन्यत्र तु नपुंसकलिङ्गे इति भावः अस्ति अत्र मन्यः। अस्तु अस्तु महोदय, अवगतं। धन्यवादः। जी, धन्यवादः महोदय। अस्तु। महोदय, आम्। नारद इति हम्म। यः शब्दः अस्ति तस्य अन्तिमपङ्क्ति को अर्थः महोदय? आद्येन तुम्ब ऊरु भरत पर्वत देवान् अन्यस्वराश्च। कुत्र भवान् कथयति किल? अन्ते महोदय, अन्ते। अत्र वा? अत्रे। हा, आ, आद्येन इति। आद्येन, हा, आद्येन तुम्बुरु भरतः पर्वतः देवलादयः सुराश्च ते ब्रह्मादिपुत्रत्वादृषयः। षष्ठीसमासो वा? अत्र पक्षद्वयं किमपि पूर्वं
चर्चितम् अस्ति वा तद् द्रष्टव्यम्। तुम्बुर एकः ऋषिः अपि अस्ति महोदय, आम् आम् तुम्बुर। आम् नाम तद् नारदाद्याः सुरर्षयः तद् तत्र हा, न तुम्बुर। आदीयते। आद्याः नारदः आद्यः येषाम्। अतः आद्यशब्देन एते एते ऋषयाः ग्राह्याः इति अत्र एतेन श्लोकेन उच्यमानं वर्तते। तुम्बुरु भरतः पर्वतः देवलः सुराश्च ते, नाम ते सुराः सन्ति। ब्रह्मादिपुत्रत्वात् ऋषयः, ब्रह्मादीनां पुत्राः ते सन्ति, अतः तेऽपि ऋषयः एव इति। षष्ठी समासो वा, अर्थात् नारदानाम् आद्याः, नारदस्य आद्याः। अस्मिन् पदे एवं षष्ठीसमासः वा करणीयः, नाम एते तु तुम्बुरादयः कुत्र उक्तः, तुम्बुरु इत्यादयः नारदस्य आद्याः सन्ति। तर्हि तदर्थम् इतिहासः द्रष्टव्यः, एते नारदापेक्षया पूर्वं जाताः वा, यदि षष्ठीसमासः स्वीकरणीयः इति भावः। अस्तु महोदय, धन्यवादः। सम्। अद्य केचन जनाः अत्र प्रथमतया आगताः, परन्तु अधुना गताः। परिचयम् इच्छामि स्म, चिन्ता नास्ति, भवतु। अन्यः कोऽपि प्रश्नः मान्यः? तर्हि वि मङ्गलम्। इत्यस्य विगत इति अपि तत्र अर्थं दीयते खलु, आम् विगत। आम्, विशिष्टः विगतः तत्तु विशेष। अस्वीकारार्थमस्ति। आमामाम्, अस्तु महोदय। येन विपरीतार्थः गम्येत, विशिष्टात् विपरीतार्थः गम्येत। अर्थद्वयमपि भवितुम् अर्हति किल। बहवः भवन्ति। विशिष्टः अपि अस्ति, विपरीतार्थः अपि अस्ति। आमाम्, बहवः अर्थाः भवन्ति। तर्हि मङ्गलं कुर्मः। यस्य आम्। ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीरा सश्रिये जामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य 47 एष पाठः अस्माकं कृते सम्पन्नतामकात्। अग्रिमे पाठे अग्रिमविषयमादाय पुनः उपस्थिताः भविष्यामः। तत्र समूहस्य प्रश्नस्य यदि मया उत्तरम् एतावता न दत्तम् अस्ति रजनीश्चि, तर्हि एकवारं स्मारयतु, तत्र पुनः एकवारं रिप्लै कृत्वा स्मारयतु यत् अस्य अस्य उत्तरं वदतु, न उक्तम् अस्ति एतावता। अहं रिक्ते काले अवश्यं तत्र वदिष्यामि मान्यः। सर्वेभ्यः प्रणामः। इतः परं प्रतिशुक्रवासरम् अवश्यं पठिष्यामः। नमो नमः। नमो नमः महोदय। धन्यवादः।